तर्हि लावण्या भगिनी तत्र प्रथमं श्लोकं वदति वा? पठामि संस्कृतं नित्यम्। अन्म्यूट् करोतु। लावण्या भगिनी श्रूयते वा? भवती म्यूट् मध्ये अस्ति। यु आर् म्यूट् लावण्या भगिनी। It's a bit, yeah, can you give me? हाँ पठामि संस्कृतं नित्यं प्रथमश्लोकः। अस्तु भगिनी प्रायः वैफै इश्यू स्यात्। अस्तु ऋचा भगिनी। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम्। सम्यक् उत्तमं। तत्र आद्या सैफोन् नाम विस्मृतवान् महोदय। रघुनाथ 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 महोदय। संस्कृतस्य प्रचाराय नैजं सर्वं ददाम्यहं संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम्। सम्यक् उत्तमं। तर्हि तत्र नन्दिता तृतीयं श्लोकम्। संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम्। सम्यक्। जय गणेश अन्तिमं श्लोकम्। हिन्दुधर्मं समाजं च पवित्रां संस्कृतिं तथा संरक्षणनुकुर्याम विश्वं शान्तिसमन्वितम्। सम्यक् उत्तमं। तत्र पूर्वं गत मासे तु मे मासे मम प्रवासः आसीत्। प्रतिसप्ताहं भिन्नानि स्थानानि गच्छामि स्म। जून् मासे अपि भवति, परन्तु प्रथमसप्ताहद्वये नास्ति, अनन्तरं भवति। तर्हि तत्र वयं गीतं प्रथमगीतं तु जानीमः इदानीं सुबोधः इति गीतं किल? सर्वे तद् गीतं जानन्ति? द्वितीयं गीतं मनसा सततं तद् गीतं जानामि। अत्र कोऽपि अस्ति वा? पूर्वम् अहं स्मरामि, तत्र तस्य आडियो अपि प्रेषितवान् इति मम स्मरणं, परन्तु प्रेषितवान् अथवा न? मनसा सततं स्मरणीयमिति प्रेषितवान् वा आडियो अथवा न? न प्रेषितवान्। अस्तु चिन्ता मास्तु, चिन्ता मास्तु। वयं तद् अद्य शृणुमः। द्वितीयं गीतं परं मनसा सततम् इति अहम् आडियो प्रेषयामि। अनन्तरं कदाचित् किमर्थं कृते अधुना तावान् समयः नास्ति, मम सङ्गणके कुत्रचित् अस्ति, तद् अहं कथञ्चित् प्राप्य अत्र वयं शृणुमः। न भगिनि तद् अभवत्। किमर्थं कृते वयं अन्ये उक्तवन्तः अग्रिमसप्ताहे करोतु भवति। तर्हि वयम् अग्रे सरामः। तत्र लावण्या भगिनी वीडियो आन् करोतु तत्र, यदि I want the video to be on in my class. Astu va? There is a reason, really a good reason that you do not want to have the video on. Astu, chinta nasti. Anyatha, this is a class, right? I mean, for example, if your child goes to school and then has something like this, teacher won't like it, right? Same thing here. So, unless, I understand there are some reasons, for example, video is not working, or you are in a place where the video cannot be shown, for example, or maybe you are not doing well, something like that, then understand. Otherwise, in my class, I want all the videos should be on. Okay, you all look very good. You are all very handsome and beautiful people. So, chinta na karaniya. Astu va? Samskrutam ye pathanti te sarve sundaraha eva. Tatra samshaya eva nasti. Astu va?
यथा संस्कृतमपि सम्यक् कृतं वयमपि भगवता सम्यक् कृताः संस्कृताः स्याम तत्र चिन्ता न करणीया। अस्तु तर्हि तत्र गतसप्ताहे किं गृहपाठः कः इति एकवारं परिशीलयामः, तदनुगुणम् अग्रे सरामः। तत्र अनेके सन्देशाः आसन्, इत्युक्ते अहमपि उक्तवान् आसं भवन्तः किञ्चित् एतद् किं वदामि तद् सम्भाषणरूपेण किञ्चित् लिखन्तु इति। सो तेन तत्र मे 23 कदा प्रेषितवान् अहं गतसप्ताहस्य गृहपाठं प्रेषितवान् वा न वा? न प्रेषितवान् एव। अस्तु तर्हि चिन्ता नास्ति। प्रायः तत्रापि प्रायः न स्यात् वा? अन्यत् प्रेषितवान् किं तद् वीडियो प्रेषितवान्, वीडियो लिङ्क् तत्रापि नास्ति वा डिस्क्रिप्शन् मध्ये? तत्रापि नास्ति। अस्तु तर्हि एवं कुर्मः। हरिप्रिया भगिनी। महोदय गृहपाठं संस्कृतभारती 5th page. There was a homework like cross. We have to do cross. Kada smriti balakah kada anayati. Those things we had to cross. That was the homework. Only those. That was the page. कदा इति वा? प्रायः गतसप्ताहे अहं पाठितवान्। तत्र कावेरीशिबिरं समाप्य गृहम् आगत्य पाठितवान्, स्मरामि। तत्र कदा इति आसीत् वा? Kim, we had to cross the words where Kim doesn't make sense. Right. Kim. kada na Kim. Balaka Kim karoti. And kada kriyapadam whether there is an uttaram nasti athva asti. सत्यं सत्यं सत्यम्। अस्तु तर्हि एवं कुर्मः। इदानीं तदेव कुर्मः। किम् इति प्रश्नः। पुनः तत्र प्रश्नाः के? तत्र प्रथमम् अस्ति तत्र किम् इति आरम्भे वयं पठितवन्तः। सः कः? सः रामः। सा का? सा सीता। तत् किं? तत् वारं। तत्र कः का किम् अथवा किं कः का, तत्र वयं तथा अभ्यासं कृतवन्तः। द्वितीयप्रश्नः अस्ति कुत्र इति प्रश्नः। तत्र उत्तररूपेण अत्र तत्र अन्यत्र सर्वत्र इति उत्तरं। तत्र कुत्र इति प्रश्नः। उदाहरणं संस्कृतवर्गः कुत्र अस्ति? संस्कृतवर्गः अत्र अस्ति। अनन्तरं मम पुस्तकं कुत्र अस्ति? मम पुस्तकं तत्र अस्ति। निर्वाचनस्य गणना, एलेक्शन काउंटिंग, वोट काउंटिंग, निर्वाचनस्य गणना कुत्र भवति? निर्वाचनस्य गणना अन्यत्र भवति, भारते। अत्र तत्र अन्यत्र। भगवान् कुत्र अस्ति? भगवान् तु सर्वत्र अस्ति। तथा अत्र तत्र अन्यत्र सर्वत्र इति उत्तरं। कुत्र इति प्रश्नः। पुनः किम् इति प्रश्नः, कुत्र इति प्रश्नः। अनन्तरं संस्कृतवर्गः। संस्कृतवर्गे कति जनाः सन्ति? संस्कृतवर्गे 22 जनाः सन्ति। 22 जनाः सन्ति। संस्कृतवर्गः। संस्कृतवर्गे कति जनाः सन्ति? संस्कृतवर्गे 22 जनाः सन्ति। कति इति तत्र प्रश्नः। संख्या तत्र उत्तररूपेण भवति। अनन्तरं पुनः कुत्र इति एव प्रश्नः। कुत्र अस्ति? कुत्र पठति? कुत्र क्रीडति? तथा। उदाहरणं संस्कृतवर्गः क्षम्यताम्, अमूल्यः संस्कृतवर्गे अस्ति। अमूल्यः कुत्र अस्ति? अमूल्यमहोदयः, अहं केवलं अमूल्यः इति वदामि,
तथा मा चिन्तयन्तु। महोदयः ज्येष्ठः, महोदय इति वक्तव्यं, परन्तु उदाहरणरूपेण तथा वदामि, तावदेव। अस्तु वा? अमूल्यः कुत्र अस्ति? अमूल्यः संस्कृतवर्गे अस्ति। संस्कृतवर्गः संस्कृतवर्गे अस्ति। आसन्दः आसन्दः। गोविन्दः कुत्र अस्ति? गोविन्दः आसन्दे अस्ति। नवनीतः एंटियोक् इति नगरं। नवनीतः कुत्र अस्ति? नवनीत नगरे अस्ति। एंटियोक् नगरे अस्ति। नवदेहली नगरं भारतदेशः अथवा भारतं। भारतदेशः भारतं। नवदेहली नगरं कुत्र अस्ति? नवदेहली नगरं भारतदेशे अस्ति। पुनः नवदेहली नगरं कुत्र अस्ति? नगरं भारते अस्ति। भारतदेशे अस्ति। भारते अस्ति। भारतदेशः भारतदेशे, भारतं भारते। नगरं नगरे, क्षम्यतां, ग्रामः ग्रामे, नगरं नगरे, देवालयः देवालये, मन्दिरं मन्दिरे। पवित्रजलं गङ्गा। पवित्रजलं कुत्र अस्ति? गङ्गायाम् अस्ति। गङ्गायाम् अस्ति। आत्रेयः पठति, शाला। आत्रेयः कुत्र पठति? शालायां पठति। शालायां पठति। आत्रेयः शालायां पठति। शाला शालायां, गंगा गंगायां। तथैव नदी नद्यां, नदी नद्यां। पुनः पवित्रजलं गंगा नदी। पवित्रजलं कुत्र अस्ति? पवित्रजलं गंगा नद्या गंगा नद्याम् अस्ति। गंगा नदी इति एकं पदं, गंगा नद्याम् अस्ति। काशी। विश्वनाथः। विश्वनाथः कुत्र अस्ति? काश्यां, काशी काश्यां। नारायणः बदरी। नारायणः कुत्र अस्ति? जगन्नाथः पुरी। जगन्नाथः कुत्र अस्ति? तो तत्र अस्ति, पठति, क्रीडति, तत्र सर्वत्र कुत्र इति प्रश्नः। उत्तररूपेण रामः रामे, सीता सीतायां, जानकी जानक्यां, वाहनं वाहने इति उत्तरम्। अस्तु वा? कुत्र गच्छति, कुत्र आगच्छति, कुत्र नयति, कुत्र आनयति, तत्र उत्तररूपेण रामः रामे तथा न भवति। तत्र तु रामः रामम्। उदाहरणं जयगणेशः कार्यालयः। जयगणेशः गच्छति। जयगणेशः कुत्र गच्छति? जयगणेशः कार्यालयं गच्छति। आत्रेयः गच्छति। आत्रेयः कुत्र गच्छति? शाला। शालां गच्छति। ऋतु भगिनी तत्र भारतदेशं। ऋतु भगिनी कुत्र गच्छति? भारतदेशं गच्छति अथवा भारतं गच्छति? भारतदेशः भारतदेशं, भारतं भारतं। भारतं भारतम्। अस्तु वा? यात्रिकः। यात्रिकः यात्रां करोति। यात्रिकः काशी। यात्रिकः कुत्र गच्छति? काशीं गच्छति। जगन्नाथस्य भक्तः पुरी। जगन्नाथस्य भक्तः कुत्र गच्छति? नरेंद्र मोदी वर्यः कन्याकुमारी। नरेंद्र मोदी वर्यः कुत्र गच्छति? कन्याकुमारीं गच्छति। कुमारी कुमारीं, जानकी जानकीं। सो गच्छति, आगच्छति, नयति, आनयति इति क्रियापदं। कुत्र इति प्रश्नः वेरी स्पेसिफिक। गच्छति, आगच्छति, नयति, आनयति। कुत्र इति प्रश्नः। रामः रामम् इति उत्तरम्।
सीता सीताम् इति उत्तरम्, जानकी जानकीम् उत्तरम्, वाहनं वाहनम् इति उत्तरम्, अस्तु वा? पुनः अन्य क्रियापदद्वयमस्ति, प्रेषयति आह्वयति। चिन्ता मास्तु, तस्मिन् विषये बहु तत्र चिन्ताम् इदानीं न कुर्मः, अनन्तरं कदाचित् पुनः पठामः, अस्तु वा? ऋतु भगिनी। महोदय 7.2 भवतु अहं भवान् पाठयामि, so what would it be for किं भवान्? पिता, पेज 30 7.2 पिता भवतु अहं भवान् पाठयामि। भवती you are into the future, hold on. इदानीमेव तदेव इदानीं भवति। पुनः किम् इति प्रश्नः, कुत्र इति प्रश्नः, कुत्र इति प्रश्नः, कति इति प्रश्नः, पुनः कुत्र इति प्रश्नः तत्र, अनन्तरं कदा इति प्रश्नः, कदा समयः, तत्र कदा इति समयः भवति। सो किं, कुत्र, कति, पुनः पैरेंथेसिस् मध्ये कुत्र इति भवतु, पुनः किमर्थं पूर्वम् आगतम् एकवारं, पुनः वयं पठितवन्तः। कदा इति प्रश्नः। संस्कृतवर्गः 6 वादने भवति, संस्कृतवर्गः कदा भवति? 6 वादने भवति, 6 वादने भवति। दीपावली दिनं, दीपावली दिनम् अथवा कार्तिकमासः, दीपावली दिनं तु आश्वयुज मासे अमावास्यां भवति, परन्तु कार्तिकमासः इति चिन्तयामः। दीपावली दीपावली कार्तिकमासः कदा भवति? कार्तिकमासे भवति, मासः मासे, मासः मासे। प्रातःकालः प्रातःकाले। नवनीतः प्रार्थनां करोति। नवनीतः कदा प्रार्थनां करोति? काले प्रार्थनां करोति। मैत्रेयी लैब् गच्छति, प्रयोगशालां गच्छति। 8 वादने वा कदा गच्छति? मीन् सामान्यतया 9 वादने। 9 वादने। मैत्रेयी 9 वादनं। मैत्रेयी कदा प्रयोगशालां गच्छति? प्रयोगशालां गच्छति। क्षम्यताम्, आत्रेयः कदा शालां गच्छति? किमपि वदतु। 8 वादने शालां गच्छति। कदा इति प्रश्नः। समयः 5 वादनं, समयः 6 वादनं। समयः इति वदामः, समयः कः? समयः 5 वादनम् इति वदामः। अथवा इदानीं समयः 23:06 वादनं, कैलिफोर्निया मध्ये 6:23 अस्ति। 23:06 वादनं। न्यूयार्क् नगरे समयः 23:09 वादनं। शिकागो नगरे 23:08 वादनं। शिकागो नगरे। डेन्वर् नगरे 7 वादनं। 23:07 कौस्तुभमहोदय, ईज़ि वे औट् न, सम्पूर्णं वक्तव्यं। 23:07 वादनं। समयः कः? तत्र समयः तु 5 वादनं 6 वादनं भवति। कदा इति प्रश्नः भवति, तत्र वादने इति भवति। संस्कृतवर्गः 6 वादने भवति। समयः 6 वादनं। संस्कृतवर्गः कदा भवति? संस्कृतवर्गः 6 वादने भवति। एकवारम् अभ्यासं कुर्मः, अस्तु वा? रम्या भगिनी, भवती किमपि कोऽपि समयः भवतु, तत्र सत्यम् असत्यं मा चिन्तयतु, अथवा तत् कार्यं करोति न करोति मा चिन्तयतु, किमपि उत्तरं वदतु, अस्तु वा?
रम्या भगिनी, भवती कदा पचति? पाककार्यं कदा पचति? मम सप्तवादने पचति। पचामि। अहम् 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 अहं सप्तवादने पचामि। पुनः भवती कदा पचति? अहं सप्तवादने पचामि। पुनः भवती कदा पचति? अहं सप्तवादने पचामि। सम्यक्। रम्या ऋचा किमपि क्रियापदं कदा इति प्रश्नः। तत्र किमस्ति? भवान् अथवा भवति इति प्रथमं पदं, कदा इति प्रश्नः, किमपि क्रियापदं पचति, क्रीडति, पठति, गच्छति, आगच्छति, वदति, रोदिति, हसति, किमपि किमपि। रम्या भगिनी, भवती किं क्रीडति? नो, कदा क्रीडति? कदा इति प्रश्नः। भवती कदा क्रीडति? अहं 10 वादने क्रीडामि। ऋचा मीरा, भवती कदा खादति? अहं सार्ध षष्ठवदनं खादति। सार्धषड्वादने। अहं सार्धषड्वादने खादामि। ऋचा भगिनी, पुनः सः एव प्रश्नः। भवती कदा खादति? अहं सार्धसप्तवादने खादामि। अस्तु। मीरा भगिनी, मीरा ऋतु, भवती सूर्योदय कदा भवति? न, भवती सूर्योदय कदा भवति? तत्र पुनः तत्र हरिप्रिया भगिनी, आत्रेयः किमपि तत्र शालायां प्राजेक्ट् भवति। यदा एतत् प्राजेक्ट् भवतु इति वदन्ति, तत्र शिक्षकः अथवा शिक्षिका प्राजेक्ट् किम् इति उक्त्वा तत्र किमपि सूचयति। किं सूचयति जानाति वा? तद् आङ्ग्लपदमस्ति, रुब्रिक् इति अस्ति। जानाति वा? न जानाति वा? अरे जानातु, इम्पार्टेण्ट् अस्ति। सो शालायां किं भवति, यदा कदापि प्राजेक्ट् ददति तत्र रूब्रिक् इति भवति। अन्यत्रापि तथैव, इदानीं शाला कार्यालये अपि किमपि प्राजेक्ट् भवति, तत्र ते वदन्ति स्पेक्स् एवम् अस्ति इत्यादिकं किल। तदनुगुणमेव तत्र यः कोऽपि जनः भवतु लिखेत्। अत्रापि यदा मम प्रश्नः भवति, रूब्रिक् भवति। रूब्रिक् किम् आसीत्? पदत्रयस्य प्रश्नः। तत्र प्रथमं पदं भवति अथवा भवान् इति प्रथमः प्रश्नः। द्वितीयं पदं कदा इति, तावदेव। तृतीयं पदं किमपि क्रियापदं। सूर्योदयः, प्रातःकाले, अन्यत् किमपि न आवश्यकं। जस्ट् 3 words, that's it. यदा भवन्तः औट्सैड् द रूब्रिक् गच्छन्ति तदा कष्टम् अनुभवन्ति। सर्वदा यत् वदामि तदेव कुर्वन्तु, अस्तु वा? सुलभं भवति। अवगच्छन्ति वा यत् वदामि? मीरा भगिनी, पुनः भवती कदा, किमपि क्रियापदं पृच्छतु। भवती कदा क्रीडति? भवती अहं पादोन 8 वादने क्रीडामि। अस्तु। मीरा भगिनी, भवती देवनागरी लिपिं जानाति वा? यस्। सो इत्युक्ते क्रियापदकोष्ठके भवती पेज् 5 and 6 एव तत्र रेफर् करोति किल? यस्। तर्हि भवती पुनः एकवारं पठतु। कुत्र ह्रस्वः, कुत्र दीर्घः इति। क्रीडति, तत्र अकारः। खादामि, तत्र आखादामि, तत्र स्थानद्वये अपि खाद
तत्र दीर्घः सर्वे न केवलं मीरा भगिनी भवन्तः सर्वे एकवारं क्रियापदकोष्टकमस्ति किल पेज् 5 and 6 जस्ट रीड दैट पठति क्रीडति भवति अस्ति लिखति तथा पुनः पुनः पठन्तु आवश्यकं किमर्थमित्युक्ते तानि क्रियापदे अत्र भवन्तु इति पुस्तके अस्ति परन्तु अत्रापि भवतु ऋतु श्याम महोदय कदा पूजयति भवान् कदा पूजयति भवान् कदा पूजयति अहं सप्तवादने पूजयामि पूजयामि श्याम रघुनाथ रघुनाथ महोदय भवान् कदा हसति अहम् 8 हसामि अन्यस्मिन् समये रोदिति सः रघुनाथ राघव भवान् कदा पिबति अहं 7 वादने पिबामि राघव प्रिया प्रिया महोदय भवती कदा वदति अहं 10 वादने वदामि वदामि वदति वदामि प्रिया जय गणेश जय गणेश भवान् कदा निद्राति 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 अहं सार्ध एकादश वादने निद्रामि अस्तु जय गणेश मैत्रेयी भवती कदा इच्छति अहं 5 वादने इच्छामि सम्यक् तत्र जगदीश महोदय किं वदति इत्युक्ते भवती तत्र पकोडा चायं कदा इच्छति इति पृच्छति सा पाकं कर्तुम् इच्छति मैत्रेयी कल्पना भवती कदा क्रीणाति म्यूट् मध्ये अस्ति कल्पना भगिनी अहं 7 वादने क्रीणामि कल्पना बालाजी बालाजी महोदय भवान् कदा स्मरति अहं 9 वादने स्मरामि सम्यक् बालाजी नन्दिता भवती कदा धावति अहं धावति 5 वादने धावामि सम्यक् नन्दिता अनंत अनंत महोदय भवान् कदा प्रक्षालयति अहं 7 वादने प्रक्षालयामि नन्दिता पुनः प्रश्नः सः एव प्रश्नः तदेव उत्तरं भवान् कदा प्रक्षालयति अहं 7 वादने प्रक्षालयामि नन्दिता पुनः सः एव प्रश्नः तदेव उत्तरं भवान् कदा प्रक्षालयति अहं 7 वादने प्रक्षालयामि अस्तु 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 अनंत शिव भवान् कदा मिलति अहं
सार्धसप्तवादने मिलामि। शिवा अमूल्य अमूल्या भगिनी अमूल्य भवती महोदय सॉरी भवान् अमूल्य भवान् महोदय भवान् कदा उत्तिष्ठति? अहं सप्तवादने उत्तिष्ठामि। अमूल्य महोदय राजेन्द्र भवान् कदा सूचयति? म्यूट् मध्ये अस्ति महोदय, राजेन्द्र जी म्यूट् मध्ये अस्ति। अहं सार्धपञ्चवादने सूचयामि। राजेन्द्र कौस्तुभः भवान् कदा स्थापयति? अहं 9 वादने स्थापयामि। पुनः प्रश्नः कः? भवान् कदा स्थापयति? कौस्तुभ अहं 9 वादने स्थापयामि। 9 वादने स्थापयामि। कौस्तुभ हरिप्रिया भगिनी कदा क्रीडति? न श्रूयते महोदय, पुनः कौस्तुभ न श्रूयते। अस्तु, प्रायः कौस्तुभ महोदयस्य वैफै इश्यू स्यात्। हरिप्रिया भगिनी कदा क्रीडति? अहं 7 वादने क्रीडामि। हरिप्रिया देविका देविका भगिनी भवती कदा शृणोति? अहं 9 वादने शृणोमि। देविका लावण्य लावण्य भगिनी भवती कदा पूजयति? अहं प्रातःकाले 5 वादने पूजयामि। अस्तु, सम्यक्। लावण्या शुभश्री भगिनी भवती कदा कार्यालयं गच्छति? अहं 7 वादने कार्यालयं गच्छामि। सम्यक्। शुभश्री श्याम महोदय, भवान् कदा पठति? अहं 6 वादने पठामि। सम्यक्। श्याम नवनीत नवनीत महोदय, भवान् कदा पतति? पतति वा? पतति। अहं 7 वादने पतामि। यथा वयं सर्वे विवाहितः, सः अपि पतितः एकवारं। अस्तु, अग्रे सरामः। पुनः किम् इति प्रश्नः, कुत्र इति प्रश्नः, कति इति प्रश्नः, पुनः कुत्र इति प्रश्नः, तत्र अनन्तरं कदा इति प्रश्नः। इदानीं पुनः किम् इति प्रश्नः भवति। उदाहरणं, नवनीतः पठति, नवनीतः पुस्तकं पठति। नवनीतः किं पठति? पुस्तकं पठति। पुस्तकं पठति। मैत्रेयी लिखति शोधपत्रं, रिसर्च पेपर। मैत्रेयी लिखति। मैत्रेयी किं लिखति? शोधपत्रं लिखति। इदानीं हास्यरूपेण वदामि, जयगणेश अन्यथा मा चिन्तयतु। जयगणेशः लिखति प्रेमपत्रं। जयगणेशः किं लिखति? मैत्रेयी शोधपत्रं लिखति। चिन्ता मास्तु। आत्रेयः लिखति, तत्र किं वदामः, प्रबन्धः इत्युक्ते एस्से। आत्रेयः लिखति प्रबन्धः। आत्रेयः किं लिखति?
लिखति किम् इति प्रश्नः तत्र रामः इति भवति रामम् इति उत्तरं सीता सीतां जानकी जानकी वाहनं वाहनम् इति तत्र उदाहरणं शिवमहोदय अमूल्यमहोदयः क्रीणाति वाहनम् अमूल्यमहोदयः किं क्रीणाति अमूल्यमहोदयः वाहनं क्रीणाति वाहनं क्रीणाति अमूल्य नवनीत किम् इति प्रश्नः किमपि सो तत्र किमस्ति भवान् इति मास्तु बालकः रामः सीता इति एकं पदम् अनन्तरं किम् इति प्रश्नः अनन्तरं तत्र किमपि भवतु क्रियापदम् एकं क्रियापदम् अस्तु वा अमूल्य नवनीत बालकः किं पृच्छति बालकः प्रश्नं पृच्छति सम्यक् बालकः पृच्छति बालकः किं पृच्छति बालकः प्रश्नं पृच्छति प्रश्नः रामः रामः रामं प्रश्नः प्रश्नम् इति नवनीत रघुनाथ महोदय छात्रः किं पश्यति छात्रः पाठं पश्यति दूरदर्शनं पश्यति चित्रं चित्रं पश्यति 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 छात्रं दूरदर्शनं पश्यति नवनीत रघुनाथ सः एव प्रश्नः तदेव उत्तरं पुनः नवनीत छात्रः किं पश्यति छात्रः दूरदर्शनं पश्यति रघुनाथ राघव राघव महोदय रघुनाथ जी छात्रः किं पठति राघव जी छात्रः इतिहासं पठति पुनः छात्रः इतिहासं पठति इतिहासः रामायणम् इति इतिहासः महाभारतम् इति इतिहासः इतिहासः रामः रामः रामम् इतिहासः इतिहासं छात्रः इतिहासं पठति सम्यक् इदानीं पुनः सर्वे रिपीट आफ्टर मी तत्र केवलं पदत्रयमेव प्रश्ने बहु तत्र अन्वेषणं यथा मैत्रेयी करोति किल शोधकार्यं रिसर्च वर्क इज नॉट रिक्वायर्ड बालकः इति एकं पदम् अस्तु वा अन्यत् किमपि पदमेव मास्तु छात्रः मास्तु रामः मास्तु किमपि मास्तु बालकः इति अस्तु वा द्वितीयं पदं किम् इति प्रश्नः तृतीयं पदं किमपि क्रियापदं तत्र क्रियापदकोष्ठकमेव द्रष्टव्यमिति नास्ति भवता मनसि नास्ति वा इदानीं you do not remember even 3-4 verbs if you do not then there's an issue with you guys telling you it has been now since March we have been studying early March April May 3 months nearly and if you cannot remember 4 verbs then either you are not paying attention at all in the class and then it's like a वयं गच्छामः किल कदाचित् मन्दिरं गच्छामः देवदर्शनार्थं न प्रसादार्थं तथा भवति all I requiring is 3 things बालकः किम् एकं क्रियापदं योजयन्तु वदन्तु क्विक् करणीयं तत्र बहु एतत् नास्ति राकेट् सैन्स् नास्ति चिन्तनं न करणीयं किमपि न करणीयं केवलं पदत्रयमेव बालकः इति एकं पदं किम् इति द्वितीयं पदम् अन्यत् किमपि क्रियापदं राघव प्रिया प्रिया भगिनी बालकः किं ददाति प्रिया भगिनी
बालकः not sure what पुस्तकं ददाति, उपनेत्रं ददाति, फलं ददाति, पुष्पं ददाति, गृहं ददाति, लेखनी किमपि ददाति। धनं ददाति, किमपि बालकः लेखनी ददाति। लेखनीं ददाति। लेखनीं सम्यक् ददाति। सो तत्र किं भवति? रामः रामं, तत्र सीता सीतां। किम् इति प्रश्नः इति भवति उत्तरम्, अस्तु वा? पुनः बालकः क्षम्यतां, रामः रामं, सीता सीतां, जानकी जानकीं, वाहनं वाहनम्, अस्तु वा? लेखनी लेखनीम्, अस्तु वा? राघव महोदय पुनः सः एव प्रश्नः। बालकः किं ददाति? बालकः लेखनीं ददाति। सम्यक्। प्रिया नन्दिता। नन्दिता भगिनी, बालकः किं शृणोति? बालकः श्लोकं शृणोति। सम्यक्। श्लोकः रामः, रामः रामं, श्लोकः श्लोकं शृणोति। प्रिया भगिनी पुनः। बालकः किं शृणोति? बालकः श्लोकं शृणोति। नन्दिता शिव। शिव महोदय, बालकः किं प्रेषयति? बालकः कन्दुकं प्रेषयति। सम्यक्। कन्दुकं कन्दुकं, कन्दुकं। वाहनं वाहनं, कन्दुकं कन्दुकं। उत्तमं। शिव देविका। देविका भगिनी, बालकः किं खेलति? क्रीडति। क्रीडति। बालकः फुट्बाल् अस्तु, फुट्बाल् क्रीडति। यस्, फुट्बाल् क्रीडति। अत्र क्रीडति इति क्रियापदं किञ्चित् भिन्नं क्रियापदं भवति। तत्र किं क्रीडति इति तत्र वयं भिन्नप्रकारेण तस्य किं वदामः उत्तरं भवति। सो क्रीडति अस्ति किल, एवं कुर्मः। इदानीम् अस्माकं गृहपाठः अपि सः एव आसीत्। क्रियापदकोष्ठकं स्वीकुर्मः। तत्र पेज् 5 and 6 अथवा 7 and 8 तत्र कालम् 1 पश्यामः। क्रमशः वयं क्रियापदानि तत्र स्वीकृत्य एवं बालकः किं पठति, बालकः किं क्रीडति, तथा अनन्तरं तत्र उत्तरं भवति न भवति इति चिन्तयामः। उत्तरं भवति उत्तमम्, उत्तरं वदामः। उत्तरं न भवति तत्र क्रॉस मार्क्, एक्स् मार्क् तत्र स्थापयामः, अस्तु वा? इदानीं पुनः सो तत्र क्रीडति इति क्रियापदं मास्तु शिवमहोदय, क्रीडति मास्तु, भवति इति मास्तु, अस्ति अपि मास्तु। तत्र एक्स् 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 इति लिखामः। अनन्तरं क्रियापदं किम् अस्ति शिवमहोदय? बालकः किं वदति? बालकः किं वदति? अस्ति अनन्तरं वदति वा क्रियापदं? किं लिखति? क्रमशः गच्छामः, अस्तु वा? लेट्स् गो वन बाय वन। बालकः किं लिखति? देविका भगिनी। बालकः श्लोकं लिखति। सम्यक्। श्लोकः रामः, रामः रामं, श्लोकः श्लोकम्। उत्तमं। देविका श्याम। बालकः किं लिखति? लिखति अभवत्। अनन्तरं क्रियापदं, क्रियापदकोष्ठके किं पठति? No. Look at page 5. Yes. After likhati, all of you look at page 5. Devanagari na janati, page 7. Balakah kim khadati? Likhati antaram khadati va? Yes. Shyamohodaya. बालकः रोटिका खादति।
रामः रामं रामः। सीता सीतां रोटिका रोटिकां सीता सीता सीतां रोटिका रोटिकां देविका भगिनी सः एव प्रश्नः बालकः किं खादति बालकः रोटिकां खादति हाँ रोटिकां खादति सम्यक् तां राजेन्द्र राजेन्द्र महोदय बालकः किं मिलति हाँ मिलति यथा क्रीडति एक्स् मार्क् तत्र किं भवति किं मिलति इति उत्तरं न भवति कदा मिलति कुत्र मिलति कदा इत्युक्ते समयः कुत्र इत्युक्ते स्थानं तत्र केन सह मिलति इति भवति तद् अनन्तरं पठामः अस्तु वा मिलति मास्तु मिलति अनन्तरं सो इदानीं किम् अभवत् क्रीडति एक्स् मार्क् भवति एक्स् मार्क् अस्ति एक्स् मार्क् मिलति एक्स् मार्क् मिलति अनन्तरं किम् अस्ति श्याम महोदय हसति हसति हाँ हसति अपि किं हसति उत्तरं नास्ति एक्स् मार्क् अनन्तरं श्याम महोदय निन्दति निन्दति हाँ तत्र उत्तरमस्ति श्याम महोदय तत्र किं भवति तत्र किम् इति न भवति कः का कः कं कं निन्दति उदाहरणं तत्र पुत्रः पिता पुत्रं निन्दति पिता कं निन्दति पिता पुत्रं निन्दति पुत्रः सः कः सः पुत्रः सः कः सः पुत्रः कः पुत्रः सः पुत्रः पुत्रः कः पुत्रं कं कम् इति प्रश्नः अथवा किम् इति न भवति कम् इति भवति यथा किं कः का तत्र किम् इत्येव तत्र भवति परन्तु कः कम् इति भवति का काम् इति connection issue, I think. इदानीं श्रूयते वा मम ध्वनिः महोदय वैफै इश्यू मम अस्तु श्याम महोदय पुनः पृच्छतु राजेन्द्र महोदय राजेन्द्र महोदय बालकः कं निन्दति बालकः चोरं निन्दति चोरः चोरः रामः रामं चोरः चोरम् उत्तमम् आरक्षकः गृह्णाति चोरः आरक्षकः कं गृह्णाति आरक्षकः आरक्षकः चोरं गृह्णाति उत्तमं राजेन्द्र हरिप्रिया बालकः किं धावति अत्रापि उत्तरं नास्ति किं धावति उत्तरं नास्ति कुत्र धावति क्रीडाङ्गणे धावति कदा धावति सप्तवादने धावति तत्र उत्तरमस्ति किं धावति उत्तरं नास्ति क्रीडति एक्स् मार्क् भवति एक्स् मार्क् अस्ति एक्स् मार्क् अनन्तरं मिलति एक्स् मार्क् हसति एक्स् मार्क् अनन्तरम् इदानीं धावति एक्स् मार्क् राजेन्द्र महोदय अनन्तरक्रियापदं किम् अनन्तर बालकः किं पतति एक्स् मार्क् किं पतति उत्तरं नास्ति कुत्र पतति गृहे पतति क्रीडाङ्गणे पतति देवालये पतति कार्यालये पतति कदा समयः भवति परन्तु किं पतति उत्तरं नास्ति एक्स् मार्क् अनन्तरक्रियापदं बालकः किं नयति उत्तरमस्ति किं नयति हरिप्रिया बालकः स्यूतं नयति उत्तमं स्यूतः रामः रामः रामं स्यूतः स्यूतम् उत्तमं हरिप्रिया अनन्त बालकः किम् आनयति बालकः सङ्गणकम् आनयति उत्तमं
So Sanganakam Vahanam. Vahanam Vahanam. Sanganakam Sanganakam. Uttamam. Ananta Nandita. Ananta Mahoday. बालकः किं त्यजति? आनयति अनन्तरं त्यजति वा क्रियापदं? वदति. अनन्तजी, you have to go. Okay. Sequence. बालकः किं वदति? बालकः काव्यं वदति. काव्यं वदति. So काव्यं वाहनं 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 काव्यं काव्यम् उत्तमं. नन्दिता कौस्तुभः. कौस्तुभ महोदय, बालकः किं स्मरति? बालकः श्लोकं स्मरति. अस्तु, श्लोकः रामः रामः रामं श्लोकः श्लोकम् उत्तमं. कौस्तुभः रम्या. रम्या भगिनी, बालकः किं गच्छति? अत्र किम् अस्ति? किं गच्छति इति न भवति, कुत्र गच्छति इति भवति. किं गच्छति न तत्र कुत्र क्रीडति भवति अस्ति तत्रापि किम् इति न भवति, अत्रापि किम् इति न भवति, कुत्र इति भवति, परन्तु उत्तरं किञ्चित् भिन्नप्रकारेण भवति. अस्तु वा? अन्यत्र रामः उदाहरणं कुत्र मिलति, कुत्र धावति तत्र पृच्छामः, देवालये मिलति इत्यादिकं वदामः. अत्र कुत्र गच्छति तत्र किं वदामः? देवालयः देवालयं गच्छति. किम् इति न भवति, कुत्र इति भवति. अस्तु वा? सो गच्छति तत्र किं कुर्वन्तु? एक्स् मार्क् मा भवतु, टिक् मार्क् एव भवतु. टिक् मार्क् सर्कल् इट्. किम् इति न भवति, कुत्र इति भवति. किं स्थाने कुत्र इति भवति. अस्तु वा? अनन्तरं क्रियापदं किं कौस्तुभ? आगच्छति. समानं तत्रापि. सो तत्र किञ्चित् भेदः अस्ति. नयति आनयति तत्रापि आसीत्. सः तत्र भेदः कः, अत्र भेदः कः, भेदः अस्ति, अनन्तरं चिन्तयामः. अस्तु वा? गच्छति आगच्छति किम् इति न भवति, कुत्र इति भवति. अस्तु वा? अस्तु, सम्यक्. अनन्तरं क्रियापदं बालकः किम् इच्छति? किम् इच्छति? रम्या भगिनी. बालकः पुस्तकम् इच्छति. सम्यक्. रम्या ऋचा. बालकः किम् उत्तिष्ठामि? उत्तिष्ठामि वा? भगिनी, भवत्याः समीपे अस्ति वा क्रियापदकोष्टकं? Yes, it's gets up. उत्तिष्ठामि. उत्तिष्ठति. तत्र उत्तिष्ठामि इति अस्ति वा तत्र? Sorry, उत्तिष्ठति. Written in English in a wrong way, so I was reading English. अस्तु. उत्तिष्ठति. सो तत्र अत्रापि एक्स् मार्क्. किम् उत्तिष्ठति उत्तरं नास्ति. अस्तु वा? अनन्तरं क्रियापदं किम्? बालकः किं पिबति? बालकः किं पिबति? ऋचा भगिनी. बालकः जलं पिबति. जलं वाहनं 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 जलं जलं बालकः जलं पिबति. ऋचा मीरा. मीरा भगिनी, बालकः किं त्यजति? बालकः शालां त्यजति. शालां त्यजति. अस्तु, शालां त्यजति. अस्तु, मीरा ऋतु. बालकः किं पश्यति? बालकः चलचित्रं पश्यति. सम्यक्. चलचित्रं वाहनं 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 चलचित्रं चलचित्रम्.
Ritu, Balaji. Next word upavishati we cannot use. Upavishati. हाँ, किम उपविशति उत्तरं नास्ति. X mark. अनन्तरं बालकः किं पृच्छति? बालकः उत्तरं पृच्छति. अस्तु, उत्तरं पृच्छति. प्रश्नं पृच्छति, उत्तरं पृच्छति, किमपि. उत्तरं वदतु इति पृच्छति. अस्तु, सम्यक्. बालाजी, कल्पना. भगिनी, बालकः किं स्लीप्स् वोंट कम राइट, किं निद्राति. हाँ, नास्ति. X mark. किं निद्राति उत्तरं नास्ति. किं ददाति. अनन्तरं प्रश्नः कः? अनन्तरं क्रियापदं किम्? किं ददाति. बालाजी, अनन्तरं निद्राति अनन्तरं किम् अस्ति? किं ददाति. ददाति. बालकः किं ददाति. कल्पना भगिनी. बालकः फलं ददाति. बालकः फलं फलं ददाति. यस. कल्पना रघुनाथ भवति किल. कल्पना मैत्रेयी. बालकः किं क्रीणाति. बालकः स्यूतं क्रीणाति. स्यूतः रामः, रामः रामं, स्यूतः स्यूतं, बालकः स्यूतं क्रीणाति. मैत्रेयी, जय गणेश. बालकः किं जानाति. बालकः श्लोकं जानाति. श्लोकः रामः, रामः रामं, श्लोकः श्लोकं, बालकः श्लोकं जानाति. जय गणेश. लावण्य. बालकः किं करोति. किं करोति. बालकः करोति is does right. किं करोति. क्रीडति. कार्यं करोति. पुस्तकं किमपि. बालकः कार्यं करोति. अस्तु. लावण्या, शुभश्री. बालकः किं स्वीकरोति. शुभश्री भगिनी. शुभश्री. अस्तु, प्रायः सा न स्यात्. लावण्या, नवनीत. लावण्या, पुनः. बालकः किं स्वीकरोति. बालकः जलं स्वीकरोति. नवनीतः, गोविन्द. बालकः किं खादति. बालकः फलं खादति. अस्तु वा. इदानीं तत्र ऋतु भगिनी पृष्टवती किल 7.2 तत् पश्यामः. अस्तु वा. 7.2 अस्ति. तत्र वयं किं कुर्मः. प्रथमं तस्य अधः अस्ति किल, तत्र कोष्टकमस्ति. कोष्टके कानिचन पदानि सन्ति. तानि पदानि अनन्तरं तत्र पेज नंबर 3 अधः कानिचन पदानि सन्ति. तानि पदानि तो पेज नंबर 3 अनन्तरं पेज नंबर 9 तत्र पदत्रयमस्ति. अहं, भवान्, भवती इति. वयं तत्र किं कुर्मः. मैप् कुर्मः. मैपिंग. अस्तु वा. उदाहरणं तम् इति अस्ति. तत्र सः, तेन सह गच्छति. उदाहरणं सः रामः. तं रामम् अहं पश्यामि. सः रामः, अहं तं पश्यामि. सः नवनीतः, अहं तं वदामि. सः तं.
सः तं यथा रामः रामं सीता सीतां जानकी जानक्यां जानक्यां न जानकीं पुनः रामः रामं सीता जानकी जानकीं अस्तु वा वाहनं तत्र वाहनं नु अस्ति एव पुनः न वाहनम् एव पुनः रामः सीता जानकी वाहनं सः कः कं सः तं कः कं पुल्लिङ्गे अस्तु वा तथैव एषः एतम् एषः एतम् तो सः तं एषः एतम् उदाहरणम् एषः मम पुत्रः मरुत् एतम् अहं शालां नयामि हरिप्रिया भगिनी वदति एषः मम पुत्रः आत्रेयः एतां शालां नयामि इति हरिप्रिया वदति जय गणेशः वदति एषा क्षम्यतां तद् न पठितवन्तः मैत्रेयी वदति एषः जय गणेशः एतम् अहं वदामि एतं वदामि एषः एतं सः तं एषः एतं कः तथैव तद् प्रथमकालम् अभवत् तम् एतं कम् एतत् पेज् नम्बर् 37 क्षम्यतां 30तमः पुटः द्वितीयकालं ताम् एतां काम् सा सीता अहं तां नमामि तां सा ताम् एषा एतां काम् अहं कां नमामि अहं सीतां नमामि अहं तां नमामि जय गणेशः वदति एषा मैत्रेयी सः जय गणेशः वदति एषा मैत्रेयी एताम् अहं नयामि कुत्रचित् नयति कार्यानेन तत्र आत्रेयः वदति एषा मम माता हरिप्रिया एताम् अहं पृच्छामि सः किमपि पृच्छति भोजनार्थं किम् इत्यादिकम् अथवा दूरदर्शनं पश्यामि वा इत्यादिकं पृच्छामि पुनः सा ताम् एषा एतां का अस्तु वा तद् द्वितीयकालम् अनन्तरं तत् एतत् किम् इति अस्ति तत् वाहनम् अहं तत् वाहनं चालयामि तत्र वाहनमस्ति तत् वाहनं मम वाहनम् अहं तत् वाहनं चालयामि तत् एव एतत् एतदेव उदाहरणम् एतत् पुस्तकम् अहम् एतत् पुस्तकं पठामि एतत् मम पुस्तकम् अहम् एतत् पुस्तकं पठामि यथा सः तं तत्तेव एतत् एततेव this is where we get confused it will take a little time चिन्ता मास्तु अस्तु वा पुनः यथा कः कं का कां किं किम् एव किम् इति अस्ति वा किम् एव भवति अस्तु वा तदेव तत्र तृतीयकालं तत् एतत् किं तदेव तत् एतत् किम् एव वा अनन्तरं किम् अस्ति भवन्तं भवतीं मां भवान् उदाहरणं श्याम महोदय भवान् श्यामः अहं भवन्तं वदामि अनन्त भवान्
अनन्तः भवान् अनन्तः अहं भवन्तं पश्यामि शिव भवान् शिवः अहं भवन्तं पृच्छामि भवान् भवन्तम् अहं शिवं पृच्छामि अहं कं पृच्छामि अहं शिवं पृच्छामि तत्र उदाहरणम् अहं शिवं पृच्छामि नवनीतं पृच्छामि नवनीता अहं भवन्तं पृच्छामि भवन्तम् अहं कं पृच्छामि अहं भवन्तं केवलं नवनीतः वदति भवान् मां पृच्छति पश्यतु अहं नवनीतं वदामि नवनीता अहं भवन्तं पृच्छामि अहं कं पृच्छामि भवान् मां पृच्छति पश्यतु अवगतं तो तत्र अहम् आम् इति भवति सः तं सा तां तत् तत् एव तथा भवान् भवन्तं तथैव भवती भवती रम्या भगिनी भवती रम्या अहं भवतीं पृच्छामि नन्दिता भवती नन्दिता अहं भवतीं पृच्छामि कः प्रश्नः महोदय अहं तं पृच्छामि अहं भवन्तं पृच्छामि डिफरेन्स् तत्र किमस्ति तम् इत्युक्ते किं सः रामः थर्ड पार्टी अस्ति भवन्तम् इत्युक्ते भवन्तं सेकेंड पार्टी ओके सः सा एषः एषा अन्यः इति अर्थः भवान् भवति इत्युक्ते भवान् भवति अभिमुखं कृत्वा वदामः अन्यः नास्ति द्वितीयः जनः इति प्रथमः जनः द्वितीयः जनः अन्यः जनः अस्तु वा अस्तु सो तत्र भवान् भवन्तं भवती भवतीम् अहम् आम् इति अस्ति इदानीं किं कुर्मः तत्र पुनः महोदय एकः प्रश्नः अस्ति एकः प्रश्नः अस्ति these things are this I mean it goes with Ramam Sitam and सत्यं सत्यं रामः रामं रामः भवति रामम् इति भवति रूपं सीता सीतां जानकी जानकीं वाहनं वाहनं तथैव सः इति भवति यथा रामः रामम् इति भवति सः तम् इति भवति तो मां तं रामं दृष्टामि न अहं न मां न अहं रामं पश्यामि तत्र पश्यतु अत्र किमस्ति अहमिति मास्तु बालकः रामं पश्यति सो बालकः रामः पश्यति बालकः रामः पश्यति इत्युक्ते बालकः रामः इति भवति आङ्ग्लभाषा वदामः बाय् द राम बाय् राम नास्ति बालकः रामं पश्यति तत्र बालकः नास्ति अहम् इति भवति अहं रामं पश्यामि इदानीं रामः मां पश्यति रामः मां पश्यति रामः अस्ति अथवा नवनीतः अस्ति नवनीतः मां पश्यति अथवा नवनीतः मां वदति नवनीतः मां कोट् अण्ड् कोट् निन्दति न निन्दति सः केवलं उदाहरणार्थं वदामि वदति निन्दति पृच्छति शृणोति वदति इत्यादिकम् अस्तु पुनः इदानीं किमिति प्रश्नः तत्र किं कुर्मः सः समयः नास्ति शीघ्रं वक्तव्यं तत्र अहम् इति भवतु अहम् इति अहङ्कारः भवतु अहम् इति वदामः अहं रामं नमामि अहं सीतां वदामि अहं
जानकीं पृच्छामि किमपि तथा वदामः अस्तु वा एकं वाक्यं वदामः नवनीत अहं जानकीं वदामि तो अहं जानकीं वदामि अस्तु वा शीघ्रं रामः रामं सीतां जानकीं किमपि किमपि भवतु किमपि क्रियापदं सम्यक् नास्ति अहं वदामि तत् क्रियापदं मास्तु अन्यत् क्रियापदम् इति अस्तु वा तर्हि ऋचा भगिनी अहं सीतां पृच्छामि अहं पृच्छामि ऋतु अहं रामं पाठयामि अहं रामं पाठयामि सम्यक् कल्पना कल्पना भगिनी म्यूट् मध्ये अस्ति अहं रामं स्मरामि सम्यक् रघुनाथ अहं शङ्करं पूजयामि सम्यक् राघव अहं हस्तं प्रक्षालयामि अस्तु हस्तं प्रक्षालयामि सम्यक् प्रिया अहं रामं पूजयामि अस्तु शिव अहम् एतां वदामि एतं वदामि अथवा एतां वदामि एतां वदामि अस्तु सम्यक् अनन्त अहं जलं पिबामि अस्तु सम्यक् लावण्य Which page is it? लावण्य भगिनी Can I give any verb? एनिथिङ्ग् Aham Ramam Smarami. अहं रामं स्मरामि उत्तमं नन्दिता अहं पाठं पठामि सम्यक् राजेन्द्र अहं रामं न त्यजामि सम्यक् कौस्तुभः अहं फलं खादामि सम्यक् हरिप्रिया अहं गीतां शृणोमि गीतां शृणोमि अस्तु शुभश्री शुभश्री अस्ति वा अस्तु रम्या अहं सीतां मिलामि अत्र सीतां मिलामि इति न भवति तत्र भिन्नः प्रयोगः भवति मिलामि मास्तु सो वयं यत्र एक्स् मार्क् लिखितवन्तः किल क्रीडति भवति अस्ति मिलति धावति उपविशति उत्तिष्ठति रोदिति हसति निद्राति तानि क्रियापदानि मा भवन्तु अन्यानि क्रियापदानि वदतु अहं फलं खादामि सम्यक् अस्तु वा सो इदानीं किम् इति प्रश्नः तत्र इति उत्तरं भवति रामः रामं सीता सीतां जानकी जानकीं वाहनं वाहनं सः इति भवति तं सा इति भवति ताम् एषः इति भवति एतम् एषा एतां तत् तत्तेव एतत् एततेव वा अनन्तरं कः कं का कां प्रश्नः किं किमेव सामान्य प्रश्नः किम् इति भवति यत्र उदाहरणम् उत्तररूपेण रामः अथवा भवान् भवति तथा उत्तरं तत्र भवति तदा तु कः का इति कं काम् इति प्रश्नः भवति अस्तु वा इत्युक्ते पुरुषः भवति महिला भवति तत्र कम् अथवा काम् इति अन्यत्र सर्वत्र अचेतनवस्तु किमपि भवतु तत्र किम् इति प्रश्नः अस्तु वा अवगच्छन्ति उदाहरणं केवलं तत्र गच्छति आगच्छति इति भवति तत्र तु किम् इति न भवति कुत्र इति भवति कुत्र गच्छति कुत्र आगच्छति अस्तु वा तर्हि
अस्मिन् सप्ताहे कृपया भवन्तः कौस्तुभ प्रश्नः? अहं मतगणनां तिष्ठामि। अहं मतगणनां पश्यामि वा? तिष्ठामि वेट्। न वेट् इति न भवति, प्रतीक्षां करोमि। प्रतीक्षां करोमि। प्रतीक्षां करोमि, सर्वे प्रतीक्षां कुर्वन्ति, सत्यम्। अस्तु, तर्हि तत्र भवन्तः किं कुर्वन्तु, इदानीं किञ्चित् अवगतवन्तः। 7.2 पुनः पठन्तु, तत्र 7.2 पुनः पठन्तु। अनन्तरं भवन्तः एव तत्र उदाहरणं, तत्र पुत्र किं भवति, पाठः पठतु न, पाठं भवान् पाठं पठतु। पुत्रः वदति अहं पाठं पठितुं न शक्नोमि इति वदति। पिता किमर्थं? तदा वदति अहं विद्यालयं न गतवान्। विद्यालयः यत्र यत्र पेरेंथिसिस् अस्ति तत्र तत्र, यथा अहम् उक्तवान्, रामः रामं, सीता सीतां, जानकी जानकीं, वाहनं वाहनं, तथा विद्यालयः विद्यालयं, भवान् भवन्तम्, अहं पुनः अहं भवती पुनः भवान् अनुजा सा कः पाठः? कः कं भवति? पाठः पाठं कः पाठं न, कं पाठं, कः कं भवति, पाठः पाठं भवति। अस्तु वा? पुनः कः पाठः? एषः पाठः, एतं पाठं, सर्वे इति अस्ति, भवन्तः न जानन्ति। सर्वान् पाठान् इति भवति। किं भवति? बहुवचने सर्वान् पाठान्, अस्तु वा? सर्वान् पाठान्। भवन्तः सर्वान् अभ्यासान् कुर्वन्तु। अहं वदामि गृहपाठः, भवन्तः न पठन्ति अपि, कुर्वन्तु, अभ्यासं कुर्वन्तु। अस्तु वा? तो पुनः पठन्तु। अनन्तरम् अत्र गत सप्ताहे अथवा पूर्वसप्ताहे अहम् उक्तवान् आसम्, सम्भाषणं लिखन्तु इति। अनेके लिखितवन्तः सन्ति। अहं किञ्चित् परिशील्य सूचितवान्, एवम् एवं भवतु इति। इतोपि अन्येपि प्रेषितवन्तः। अद्य वा श्वः वा तद् परिशील्य अहं पुनः वदामि कुत्र इति। भवन्तः सम्यक् एव लिखितवन्तः। इदानीं भवन्तः किं कुर्वन्तु, अत्र सम्भाषणमस्ति किल, एतादृशमेव सम्भाषणं, सामान्यं सम्भाषणं तत्र स्वीकृत्य भवन्तः पुनः अत्र यथा अस्ति तथैव मा लिखन्तु, किञ्चित् भिन्नं भवतु। उदाहरणं मैत्रेयी लिखेत्, तस्याः विश्वविद्यालये शोधकार्यं करोति किल, तस्मिन् विषये किमपि लिखेत्। अथवा शिवमहोदयः कार्यालये किं भवति तद् लिखेत्। नन्दिता किं करोति भवती? कार्यालये सो तत्र भवती कार्यालये अन्य सहोद्योगिनी कोलीग् जनः, तेन तया सह किमपि सम्भाषणं भवति, तद् लिखतु। तथा भिन्नजनाः, तत्र हरिप्रिया भगिनी आत्रेयस्य खासपादः इति उक्तवती किल, भवत्याः आत्रेयस्य च सम्भाषणं तत्र लिखतु। तथा अस्तु वा? सर्वे पुनः लिखन्तु, अनन्तरं प्रेषयन्तु। मम कृते दिनद्वयं दीयताम्, डोण्ट् सेण्ड् इट् रैट् अवे। वेन्स्डे अनन्तरं प्रेषयन्तु। किमर्थम् इत्युक्ते भवतां मम बैक्लाग् अस्ति किल परिशीलनकार्यं,
तत् करोमि अनन्तरं भवन्तः यदा अहं समापयामि तदा भवन्तः नूतन सम्भाषणं प्रेषयन्तु अस्तु वा एतावत् पर्यन्तं तत्र कोऽपि प्रश्नः अग्रिमसप्ताहे वयम् अग्रे सरामः एतावत् पर्यन्तम् एतत् पठितवन्तः किल तत्र किम् इति प्रश्नः अनन्तरं कुत्र इति प्रश्नः कति इति प्रश्नः पुनः कुत्र इति प्रश्नः कदा इति प्रश्नः अनन्तरं पुनः किम् इति प्रश्नः इदानीम् अस्तु वा सो किं कुत्र कदा कुत्र पेरेंथिसिस् क्षम्यतां किं कुत्र कति कुत्र इति पेरेंथिसिस् कदा किम् इति पेरेंथिसिस् अस्तु वा पेरेंथिसिस् इत्युक्ते इट्स् रिपीटिंग बट इन अ डिफरेंट फॉर्मेट तत्र अस्तु वा अत्र अवतार इति वदन्ति किल तथा नूतन अवतार तत्र कुत्र पेरेंथिसिस् किं किं पेरेंथिसिस् अस्तु वा हा सो पुनः सो कृपया एतत् चिन्तयन्तु अस्मिन् सप्ताहे चिन्तयित्वा भवतां कोऽपि प्रश्नः अस्ति सन्देहः अस्ति वाट्साप् मध्ये वा अथवा वर्गे वा सूचयन्तु पुनः किम् इति प्रश्नः कुत्र इति प्रश्नः कति इति प्रश्नः कुत्र पेरेंथिसिस् कदा किं पेरेंथिसिस् अस्तु वा अवगतवन्तः किल अस्तु सो तर्हि वयम् इदानीं अत्र विरमामः तत्र एकं सुभाषितं तत्र गतसप्ताहे कः किं सुभाषितम् आसीत् अत्र एतद् अभवत् किल किं पुस्तकार्थ पुस्तकस्था तु या विद्या अभवत् तत्र अनन्तरं एतदपि अभवत् किल काव्यशास्त्रविनोदेन इति अभवत् वा श्लोकः न अभवत् किल तदेव वयं श्लोकं पठित्वा गच्छामः सुभाषितम् एवमस्ति शृण्वन्तु काव्यशास्त्रविनोदेन कालो गच्छति धीमताम् पुनः काव्यशास्त्रविनोदेन कालो गच्छति धीमताम् व्यसनेन तु मूर्खाणां निद्रया कलहेन वा व्यसनेन तु मूर्खाणां निद्रया कलहेन वा इति सुभाषितम् तो तत्र जनाः विधा भवन्ति उदाहरणं बुद्धिमान् इति जनः मूर्खः इति अपरः धीमान् इत्युक्ते बुद्धिमान् एकवचने धीमान् धीमन्तः बुद्धिमन्तः इति तो धीमन्तः इत्युक्ते बुद्धिमन्तः जनाः किं कुर्वन्ति काव्यशास्त्रविनोदेन तेषां कालः गच्छति सो काव्यशास्त्रम् इत्युक्ते पठन्ति उत्तमानि कार्याणि कुर्वन्ति यत् करणीयं तत् कुर्वन्ति तत्र इन्स्टाग्राम टिक्टाक् तत्र समययापनं न कुर्वन्ति सो इत्युक्ते उत्तमतया समययापनं कुर्वन्ति तेषां समयः तथा गच्छति परन्तु मूर्खाः इति अन्ये सन्ति वयं न भवन्तः सर्वे धीमन्तः बुद्धिमान् जनाः भवन्तः तो मूर्खाणां समयः कथं गच्छति व्यसनेन व्यसनं नाम यत् कार्यं तत् न करणीयं तादृश तत्रैव तेषाम् आसक्तिः भवति यथा अहम् उक्तवान् सोशियल् मीडिया भवेत् अथवा अन्यत् किमपि भवेत् इत्यादिकम् अथवा तेषां समयः कथं गच्छति निद्रया अधिककालं निद्रां कुर्वन्ति तेन समययापनं कुर्वन्ति अथवा कलहेन विना कारणं जनैः अन्यैः जनैः सह किमपि कलहं कुर्वन्तः भवन्ति एव कदापि शान्तिः न भवति तैः सह तथा तेषां समयः गच्छति धीमतां समयः काव्यशास्त्रविनोदेन गच्छति काव्यं पठन्ति शास्त्रं पठन्ति उत्तमानि कार्याणि कुर्वन्ति तेन विनोदं प्राप्नुवन्ति तेन तेषां कालः गच्छति
परन्तु मूर्खाणां कालः तेषामपि कालः गच्छति, कालः सर्वेषां कालः गच्छति एव, तेषां कालः कथं गच्छति? एवं व्यसनेन निद्रया कलहेन गच्छति। अहं सुभाषितं द्विवारं वदामि, प्रथमवारं शृण्वन्तु, द्वितीयवारं भवन्तः अपि वदन्तु, अस्तु वा? काव्यशास्त्रविनोदेन कालो गच्छति धीमतां, कालो गच्छति धीमतां, व्यसनेन तु मूर्खाणां निद्रया कलहेन वा इति सुभाषितम्। अनन्तरं वाट्साप् मध्ये वयं प्रेषयामः, अस्तु वा? अत्र विरमामः, तत्र मङ्गलश्लोकम् उक्त्वा, अस्तु वा? नवनीत, सर्वे भवन्तु सुखिनः। म्यूट् मध्ये अस्ति। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। शुभरात्रिः। तत्र भारते सर्वं सुष्ठु भवतु इति भगवन्तं सम्प्रार्थ्य वयं विरमामः। सर्वे एकवारं कैमरा प्रति मुखं दर्शयन्तु, वयं फोटो स्वीकुर्मः, ग्रुप् फोटो, बहु कालः अतीतः। तो लावण्या भगिनी, शुभश्री भगिनी, शक्यते चेत् आन् कुर्वन्तु शीघ्रम्। 1 2 3 अस्तु। सर्वे पश्यन्तु। सम्यक्, उत्तमं। तर्हि वयम् अग्रिमसप्ताहे मिलामः। अनन्तरं ततः वयं अग्रे किमिति चिन्तयामः, अस्तु वा? नमो नमः। शुभरात्रिः। धन्यवादः। शुभरात्रि।